श्रीवामनस्तोत्रम्। अदितिरुवाच नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारिणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि ह्यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवस्त्यक्तसङ्गाणां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितं यत्पादाब्जजलक्लिन्न सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितं यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसु निष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम् ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकम् हृत्पद्मनिलयो ज्ञानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणम् यन्मुखाद् ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी तथैव ऊरुतो वैश्यः पद्भ्यां शूद्रो अजायत मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषः मुखादिन्द्रस्तथाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमः त्वमीशानस्त्वमन्तकः त्वमग्निर्निरृतिश्चैव वरुणस्त्वं दिवाकरः देवाश्च स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाक्षुरुक्षालितस्तनी अनुग्राह्यास्मि देवेश हरे सर्वादिकारण अकण्टकश्रियं देवी मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तीह किं मां मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतान्न हन्तुमिच्छामि मत्सुता दिदिजायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्वपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्राधनं सम्पत् न हीयन्ते कदाचन अन्ते मत्पदमाप्नोति
यद्विष्णोः परमं शुभम्। पद्मपुराणान्तर्गत श्रीवामनस्तोत्रं सम्पूर्णम्। श्रीवामनस्तुतिः। अव्याद्वो वामनो यस्य कौस्तुभप्रतिबिम्बिता कौतुकालोकिनी जाता जाठरीव जगत्त्रयी। अङ्घ्रिदण्डो हरेरोर्ध्वमुत्क्षिप्तो बलिनिग्रहे विधिविष्टरपद्मस्य नालदण्डो मुदेस्तु नः। खर्वग्रन्थिविमुक्तसन्धिविलसद्वक्षस्फुरत्कौस्तुभम् निर्यन्नाभिसरोजकुड्मलपुटी गम्भीरसामध्वनी। पात्रावाप्तिसमुत्सुकेन बलिना सानन्दमालोकितम् पायाद्वः क्रमवर्धमानमहिमाश्चर्यं मुरारेर्वपुः। हस्ते शस्त्रकिनाङ्गितोरुणविभाकिर्मीरितोरस्थलो नाभिप्रेङ्खदलिर्विलोचनयुगप्रोद्भूतशीतातपः। बाहूर्मिश्रितवह्निरेष तदिति व्याक्षिप्य वाक्यं कवेः तारैरध्ययनैर्हरन् बलिमनः पायाज्जगद्वामनः। स्वस्ति स्वागतमर्त्यहं वद विभो किं दीयतां मेदिनी। कामात्रा मम विक्रमत्रयपदं दत्तं जलं दीयतां। मा देहीत्युषणाब्रवीद्दरिरयं पात्रं किमस्मात् परं चेत्येवं बलिनार्चितो मखमुखे पायात् स वो वामनः। स्वामी सन्भुवनत्रयस्य विकृतिं नीतोऽसि किं याज्ञया यद्वा विश्वसृजा त्वयैव न कृतं तद्दीयतां ते कुतः। दानं श्रेष्ठतमाय तुभ्यमतुलं बन्धाय नो मुक्तये विज्ञप्तो बलिना निरुत्तरतया ह्रीतो हरिः पातु वः। ब्रह्माण्डच्छत्रदण्डः शतधृतिभवनाम्बोरुहो नालदण्डः क्षोणीनौकूपदण्डः क्षरदमरसरित्पट्टिका केतुदण्डः ज्योतिश्चक्राक्षदण्डस्त्रिभुवनविजयस्तम्भदण्डोऽङ्घ्रिदण्डः श्रेयस्त्रैविक्रमस्ते वितरतु विबुधद्वेषिणां कालदण्डः। यस्मादाक्रमतोऽद्यां गरुडमणिशिला केतुदण्डायमानात् आस्योतन्त्यावभासे सुरसरिदमला वैजयन्तीव कान्ता। भूमिष्ठो यस्तथान्यो भुवनगृहमहास्तम्भशोभां ददानः पातामेतौ पयोजोदरललिततलौ पङ्कजाक्षस्य पादौ। कस्त्वं ब्रह्मण्णपूर्वः क्व च तव वसतिर्याखिला ब्रह्मसृष्टिः कस्ते नाथो ह्यनाथः क्व स तव जनको नैव तातं स्मरामि। किं तेऽभीष्टं ददामि त्रिपदपरिपिता भूमिरल्पं किमेतत् त्रैलोक्यं भावगर्भं बलिमिदमवदद्वामनो वः स पायात्। श्रीवामनस्तुतिः सम्पूर्णा। श्रीमद्भागवतान्तर्गतवामनस्तोत्रम्। अदितिरुवाच यज्ञेश यज्ञपुरुषाच्युततीर्थपाद तीर्थश्रवश्रवणमङ्गलनामधेय आपन्नलोकवृजिनोपशमोदयाद्य शम्नः कृधीश भगवन्नसि दीननाथः। विश्वाय विश्वभवनस्थितिसंयमाय स्वैरं गृहीतपुरुषक्तिगुणाय भूम्ने स्वस्थाय शश्वतुपबृंहितपूर्णबोध
व्यापादितात्मतमसे हरये नमस्ते। आयुः परं वपुरभीष्टमतुल्यलक्ष्मीः द्यौर्भूरसाः सकलयोगगुणास्त्रिवर्गः ज्ञानं च केवलमनन्तभवन्ति दृष्टात् त्वत्तोनृणां किमु सपत्नजयादिराशीः। श्रीमद्भागवतान्तर्गतवामनस्तोत्रं सम्पूर्णम्। श्रीवामनस्तोत्रम्। अदितिरुवाच नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारिणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि ह्यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवस्त्यक्तसङ्गाणां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितं यत्पादाब्जजलक्लिन्न सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितं यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसु निष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम् ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकम् हृत्पद्मनिलयो ज्ञानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणम् यन्मुखाद् ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी तथैव ऊरुतो वैश्यः पद्भ्यां शूद्रो अजायत मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषः मुखादिन्द्रस्तथाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमः त्वमीशानस्त्वमन्तकः त्वमग्निर्निरृतिश्चैव वरुणस्त्वं दिवाकरः देवाश्च स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाक्षुरुक्षालितस्तनी अनुग्राह्यास्मि देवेश हरे सर्वादिकारण अकण्टकश्रियं देवी मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तीह किं मां मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता
एतान्न हन्तुमिच्छामि मत्सुता दिदिजायतः तान हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्वपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्राधनं सम्पत् न हीयन्ते कदाचन अन्ते मत्पदमाप्नोति यद्विष्णोः परमं शुभम्। पद्मपुराणान्तर्गत श्रीवामनस्तोत्रं सम्पूर्णम्। श्रीवामनस्तुतिः। अव्याद्वो वामनो यस्य कौस्तुभप्रतिबिम्बिता कौतुकालोकिनी जाता जाठरीव जगत्त्रयी अङ्घ्रिदण्डो हरेरोर्ध्वमुत्क्षिप्तो बलिनिग्रहे विधिविष्टरपद्मस्य नालदण्डो मुदेस्तु नः खर्वग्रन्थिविमुक्तसन्धिविलसद्वक्षस्फुरत्कौस्तुभम् निर्यन्नाभिसरोजकुड्मलपुटी गम्भीरसामध्वनी पात्रावाप्तिसमुत्सुकेन बलिना सानन्दमालोकितम् पायाद्वः क्रमवर्धमानमहिमाश्चर्यं मुरारेर्वपुः हस्ते शस्त्रकिनाङ्गितोरुणविभाकिर्मीरितोरस्थलो नाभिप्रेङ्खदलिर्विलोचनयुगप्रोद्भूतशीतातपः बाहूर्मिश्रितवह्निरेष तदिति व्याक्षिप्य वाक्यं कवेः तारैरध्ययनैर्हरन् बलिमनः पायाज्जगद्वामनः स्वस्ति स्वागतमर्त्यहं वद विभो किं दीयतां मेदिनी कामात्रा मम विक्रमत्रयपदं दत्तं जलं दीयतां मा देहीत्युषणाब्रवीद्दरिरयं पात्रं किमस्मात् परं चेत्येवं बलिनार्चितो मखमुखे पायात्सवो वामनः स्वामी सन्भुवनत्रयस्य विकृतिं नीतोऽसि किं याज्ञया यद्वा विश्वसृजा त्वयैव न कृतं तद्दीयतां ते कुतः दानं श्रेष्ठतमाय तुभ्यमतुलं बन्धाय नो मुक्तये विज्ञप्तो बलिना निरुत्तरतया ह्रीतो हरिः पातु वः ब्रह्माण्डच्छत्रदण्डः शतधृतिभवनाम्बोरुहो नालदण्डः क्षोणीनौकूपदण्डः क्षरदमरसरित्पट्टिका केतुदण्डः ज्योतिश्चक्राक्षदण्डस्त्रिभुवनविजयस्तम्भदण्डोऽङ्घ्रिदण्डः श्रेयस्त्रैविक्रमस्ते वितरतु विबुधद्वेषिणां कालदण्डः यस्मादाक्रमतोऽद्यां गरुडमणिशिला केतुदण्डायमानात् आस्योतन्त्यावभासे सुरसरिदमला वैजयन्तीव कान्ता भूमिष्ठो यस्तथान्यो भुवनगृहमहास्तम्भशोभां ददानः पातामेतौ पयोजोदरललिततलौ पङ्कजाक्षस्य पादौ कस्त्वं ब्रह्मण्णपूर्वः क्व च तव वसतिर्याखिला ब्रह्मसृष्टिः कस्ते नाथो ह्यनाथः क्व स तव जनको नैव तातं स्मरामि किं तेऽभीष्टं ददामि त्रिपदपरिपिता भूमिरल्पं किमेतत् त्रैलोक्यं भावगर्भं बलिमिदमवदद्वामनो वः सपायात्। श्रीवामनस्तुतिः सम्पूर्णा।
श्रीमद्भागवतान्तर्गतवामनस्तोत्रम्। अदितिरुवाच यज्ञेश यज्ञपुरुषाच्युततीर्थपाद तीर्थश्रवश्रवणमङ्गलनामधेय आपन्नलोकवृजिनोपशमोदयाद्य शम्नः कृधीश भगवन्नसि दीननाथः। विश्वाय विश्वभवनस्थितिसंयमाय स्वैरं गृहीतपुरुषक्तिगुणाय भूम्ने स्वस्थाय शश्वतुपबृंहितपूर्णबोध व्यापादितात्मतमसे हरये नमस्ते। आयुः परं वपुरभीष्टमतुल्यलक्ष्मीः द्यौर्भूरसाः सकलयोगगुणास्त्रिवर्गः। ज्ञानं च केवलमनन्तभवन्ति दृष्टात् त्वत्तोनृणां किमु सपत्नजयादिराशीः। श्रीमद्भागवतान्तर्गतवामनस्तोत्रं सम्पूर्णम्।